Jai Shri Krishna. The 79th Dashakam is composed in the Vrittam called Dhruta Vilamitam. It contains 12 letters in each pada. Balasameta balanugato bhavane puramagahata bhishmakamanitah dvijasudam tvadupagamavadinam dhritarasa tarasa prananamasa भुवनकान्तमवीक्ष्य भवत्वपुः नृपसुतस्य निशम्य च चेष्टितम् विपुलखेदजुषाम् पुरवासिनाम् सरुदितैरुदितैरगमन्निशा तदनुवन्दितुमिन्दुमुखी शिवाम् विहितमङ्गलभूषणभासुरा निरगमद्भवतर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुताम् परिपूज्य च सादरम् मुहुरया च तत्पदपङ्कजे निपतिता पतिताम् तव केवलम् समवलोककुतूहलसङ्कुले नृपकुले निभृतम् त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरम् रुचिरञ्जितदिङ्मुखा भुवनमोहनरूपरुचा तथा विवशिता किल राजकदम्बया त्वमपि देव कटाक्षविमोक्षणैः प्रमदया मदयाम् च कृषे मनाक् क्वनु गमिष्यसि चन्द्रमुखीति ताम् सरसमेत्य करेण हरन्क्षणात् समधिरोप्य रथम् त्वमपाहृताः भुवि ततो विततो निनदो द्विषाम् क्वनु गतः पशुपालयिते क्रुधा कृतरणाय धुभिश्च जिता नृपाः न तु भवानुदचाल्य ततैरहो पिशुनकैशुनकैरिव केसरी तदनु रुक्मिणमाहतमाहवे वदमुपेक्ष्य निबध्य विरूपयन् हृदमदम् परिमुच्य बलोक्तिभिः पुरमयारभया सह कान्तया नवसमागमलज्जितमानसाम् प्रणयकौतुकजृम्भितमन्मथाम् अरमय खलु नाथ यथा सुखम् रहसि ताम् असिताम् शूलसन्मुखीम् विविधनर्मभिरेव महर्निशम् प्रमदमाखलयन् पुनरेकदा रुजुमते किल वक्रगिरा भवान् वरतनोरतनोदतिलोलताम् तदधिकैरतलालनकौशलैः प्रणयिनीम् अधिकम् सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदताम् गततान्तिमपाकुरु. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.